त्रिदलम् त्रिगुणाकारम् त्रिनेत्रञ्च त्रिधायुधम् त्रिजन्म पापसंहारम् एकबिल्ब्वम् शिवार्पणम् त्रिशाकै बिल्बपत्रैश्च अच्छिदै कोमलैः शुभै तव पूजां करिष्यामि एक बिल्ब्वम् शिवार्पणम् कोटिकन्या महादानम् तिलपर्वतकोटयः काञ्चनं क्षीणदानेन एकबिल्बं शिवार्पणम् काशीक्षेत्रनिवासञ्च कालभैरवदर्शनम् प्रयागे माधवम् दृष्ट्वा एकबिल्बं शिवार्पणम् इन्दुवारे व्रतं स्थित्वा निराहारो महेश्वरः ौष्यामि देवेश एकबिल्वं शिवार्पणम् रामलिङ्गप्रतिष्ठा च वैवाहिक कृतम् तथा तटाकानि च सन्धानम् एकबिल्बं शिवार्पणम् अखण्ड च आयुधं शिवपूजनम् कृतं नाम सहस्रेण एकबिल्वम् शिवार्पणम् उमया सह देवेश नन्दिवाहनमेव च भस्मलेपन सर्वाङ्गम् एकबिल्वम् शिवार्पणम् सालग्रामेण विप्राणाम् तटाकम् दश कूपयो यज्ञकोटिसहस्रश्च एकबिल्वम् शिवार्पणम् दन्ति कोटिसहस्रेषु अश्वमेधशतक्रतौ कोटिकन्या महादानम् एकबिल्बं शिवार्पणम् बिल्वाणाम् दर्शनं पुण्यं स्पर्शनं पापनाशनम् अघोरपापसंहारम् एक बिल्वम् शिवार्पणम् सहस्रवेद ब्रह्मस्थापनमुच्यते अनेकव्रतकोटीनाम् एक बिल्बम् शिवार्पणम् अन्नदान सहस्रेषु सहस्रोपनयनम् तथा अनेकजन्म पापानि शिवार्पणम् बिल्वाष्टकमिदं पुण्यम् यः पटे शिवसन्निधौ शिवलोकमवाप्नोति एकबिल्वं शिवार्पणम्